कदली गर्भसम्भूतं कर्पूरं सुप्रदीपितम् आरार्तिक्यमहं कुर्वे पश्य मे वरदा भव जलेन शीतलीकरणं पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनं परमात्माभिवन्दनम् आरार्तिक्यग्रहणं पापोऽहं पापकर्माहं पापात्मा पापसम्भव त्राहि मां पार्वतीनाथ सर्वपापहरो भव हस्तौ प्रक्षालनं मन्त्रपुष्पाञ्जलिः ॐ जन्मेन यज्ञमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्न पेहनाकं महिमानः सचन्दत्र पूर्वे साध्याः शान्तिदेवाः गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीं पुरपतिं भज विश्वनाथं गङ्गा गङ्गेति यो ब्रूयात् योजनानां सतैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं क्रियाणं परमेश्वरी